ॐ श्रीगणेशाय नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। भूमौ स्खलितपादानां भूमिरेव अवलम्बनं त्वयि जातापराधानां त्वमेव शरणं शिवे। शिवशक्ता युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांशं पांसुं तव चरणपङ्खेरुहभवं विरिञ्चिः सञ्चिन्वन् विरजयति लोकानविकलं वहत्येनं चौरिः कथमपि सहस्रेण शिरसां हरसंशुद्ध्यैनं भजति भसितोत्थूलनविधिम्। अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरीं जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयात्रातुं धातुं फलमपि च वाञ्छासमधिकौ शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनाम् अप्यन्तः प्रभवति हि मोहाय महतां। धनुः पौष्पं मौर्वीं मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वो हिमगिरिसुते कामपि कृपां पाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीधामा करिकलभकुम्भस्तननद परीक्षीणा मध्ये परिणतसरश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिक। सुधासिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीं मूलाधारे कमपि मणिपूरे हुतवहौ स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये। सकलमपि भित्त्वा कुलपदौ सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः। अवाप्य स्वां भूमिं भुजगनिभमद्युष्ठवलयो स्वमात्मानौ कृत्वा स्वपिशिकुलकुण्डे कुहरिणी।